नमो नमः। श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथानां विषये आलोचनां कुर्मः। वस्तुतः अस्मिन्नेव समये भारतवर्षे अनेके छात्राः शिक्षाशास्त्रिकक्षायां पठन्ति, शिक्षाशास्त्रीं च कुर्वन्ति। तेषां शिक्षाशास्त्रिछात्राणाम् उपकारार्थम् अहं लघु लघु कथाः प्रेषयामि। अनया कथया सर्वेषाम् उपकारः भवतीति अहं चिन्तयामि। अद्य वयम् एकां लघुकथां जानीमः। एतस्याः लघुकथायाः शीर्षकस्य नाम इदं भवति, यथा दानं तथा ईर्ष्या। एकदा ऋषयः राजानं जनकं प्रति गतवन्तः। ऋषीन् दृष्ट्वा जनकः सिंहासनात् अवतीर्य प्रणामम् अकरोत्। तदनु आसने उपविश्य पृष्टवान्, ऋषिवराः, भवताम् आगमनस्य किं कारणम्? अहं भवतां कां सेवां कर्तुं शक्नुयाम् इति। ऋषयः अब्रुवन्, भोः राजन्, नगरस्य निकटे एकं गुरुकुलम् अस्ति। तस्मिन् गुरुकुले 1,000 ब्रह्मचारिणः अधीयते। आश्रमस्थ ब्रह्मचारिणां कृते दुग्धं पानीयमस्ति इति राजा उक्तवान्। एतावता अलम् अहं युष्मभ्यं 1,000 गाः ददामि इति प्रागेव प्रतिज्ञामकरवम्। तथा सर्वासां गवां शृङ्गेषु सुवर्णकङ्कणं परिधापयिष्यामि, इत्युक्ते परिधारयिष्यामि इत्यपि प्रतिज्ञाम् अकरवम्। राजा जनकः ज्ञानी विद्वदनुरागी च आसीत्। अस्मात् सः ऋषिवरान् अपृच्छत्। ऋषिवराः, अहं भवतः एकं प्रश्नं प्रख्यामि। भवन्तः मम प्रश्नस्य समाधानं कर्तुं प्रभवेयुः वा? ऋषयः ऊचुः, राजन्, भवान् पृच्छतु। राजा पृष्टवान्, मम करपुटे किमर्थं केशः नास्ति? ऋषिवराः उत्तरं प्रायच्छन्,
भवान् अधिकं दानं प्रयच्छति अस्मात् भवतः करोपरि केशः नास्ति अनेन राजा न सन्तुष्टोऽभूत् पुनः राजा पृष्टवान् किमर्थं भवतां हस्तेषु केशः नास्ति इति वयम् अधिकं दानं स्वीकुर्मः अस्माकं हस्तेषु केशः नास्ति राजा जनकः अनेन सन्तुष्टो नाभवत् अपि चोक्तवान् संसारे किमर्थं केषाम् अपि हस्तेषु केशाः न सन्ति ऋषिवराः उत्तरम् ऊचुः भवन्तः अधिकं दानं प्रयच्छन्ति वयम् अधिकं दानं नयामः एतदेव दृष्ट्वा जनाः हस्तान् अमृशन्ति अतः तेषां हस्तेषु केशाः नैव सन्ति संसारे सर्वापेक्षया दुःखस्य किं निदानम् ईर्ष्या अनया ईर्ष्यया जनाः दुःखानि अनुभवन्ति तथा अन्यस्य सुखं वीक्ष्य अधिकं दुःखमाप्नुवन्ति अद्य केवलम् एतावता एकां कथां वयं ज्ञातवन्तः पुनः श्वः द्वितीयां कथां ज्ञास्यामः धन्यवादाः नमो नमः।